पादुकाभ्य नमो नमः श्री गुरुपादुकाभ्य। ॐ शमका जयकदन्ताच्च कपिलगजगणक विगणनाशो विनायक नम्रशेखरगणाध्यक्ष बालचन्द्र गजानन नादिशितानि नामानि जपणे शृणुयादपि विद्यारम्भे विवाहे च प्रवचने गमे तदा सङ्ग्रामे सङ्कटे चैव विघ्नतश्च न जायते। ॐ श्री विष्णुयमारम्भ करमशिवाय शिवाय शिवाय मङ्गल्ये वरण्यं वरदं शुभं नारायण नमस्कृत्यं जपकरमाणिकारयि नविदातं चिदार्थं वचिता चासुरासुरि सर्वविघ्नाविनाशाय गणाधिपतये नमः। गणानन्दं गणपति वामहि ज्ञानन्दं प्रियोदयं वामशो गणपते नमः। गणपति वामह्याम्यत्राचमनस्य नम नम जीवनस्य तमस्य तमनशुत समय वरुणाय नमः। बजे दिलु, पोपुंगे दिलु। कृष्णेन नवग्रहमावह्यामि नवग्रहत्रा च।